श्रीगुरुभ्यो नमः। हरिः ओम्। आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। मञ्चे विराजमानान् अध्यक्षान् विदुषश्च सगौरवं प्रणिपत्य शब्द अनित्यत्ववादम् अधिकृत्य यथामति वक्तुं प्रयते। पूर्वं प्रामाण्यम् उत्पत्तौ ज्ञप्तौ च परतः इति समर्थितमस्ति। तत्र वेदे आप्तोक्तत्वम् आवश्यकं। वेदजन्यज्ञाने प्रामाण्यं वेदगतेन आप्तोक्तत्वेन जायते। एवं वेदजन्यज्ञाने प्रामाण्यं महाजनपरिगृहीतवाक्यजन्यत्वेन हेतुना अनुमातव्यम् इति पूर्वमुक्तं। तदुपरि आक्षेपः वर्तते, लौकिकं वचः यद्वर्तते तत्र दोषसंभावना वर्तते। तस्मात् तत्र वचसि आप्तोक्तत्वम् आवश्यकं, तेनैव तज्जन्यज्ञाने प्रामाण्यं जायते इति स्वीक्रियते। परन्तु वेदः न तादृशः, वेदः नित्यः। तस्मात् नित्यत्वाद् वेदे दोषसंभावनापि नास्ति। तस्मात् ज्ञानं येन वेदेन जायते तेनैव तत्र प्रामाण्यं जायताम्। तत्र आप्तोक्तत्वस्य अपेक्षा नास्ति। यदा आप्तोक्तत्वस्य अपेक्षा नास्ति तदा वेदस्य कश्चन आप्तः वक्ता इति ईश्वरः नैव सिद्ध्यति इति आक्षेपः। तत्र ग्रन्थकाराणां समाधानं वर्तते, वेदनित्यत्वमेव नैव सिद्ध्यति इति। वेदनित्यत्वम् असिद्धं। कथम् इत्युक्ते, वेदः नाम वर्णसमूहः एव, नान्यः। वर्णाश्च स्वयम् अनित्याः वर्तन्ते। तस्मात् तत्समूहरूपः वेदः अनित्यः एव। वर्णानाम् अनित्यत्वविषये किं प्रमाणमित्युक्ते, प्रत्यक्षम् अनुमानञ्च अत्र प्रमाणमित्युक्तं। प्रत्यक्षं च वर्तते, पूर्वं श्रुतः गकारः इदानीं नास्ति इति। पूर्वम् आसीत् गकारः इदानीं नास्ति इति इदं प्रत्यक्षं वर्णध्वंसविषयकं वर्तते। तस्मात् वर्णध्वंसविषये प्रत्यक्षं प्रमाणं भवति। एवं निवृत्तः कोलाहलः इति प्रत्यक्षं जायते। कोलाहलः नाम अस्पष्टः वर्णस्तोमः एव कोलाहलः इत्युच्यते। वर्णस्तोमस्य ध्वंसं निरूपयति, इदं विषयीकरोति, इदं प्रत्यक्षं। तस्मात् वर्णध्वंसविषयकं प्रत्यक्षम् इदं वर्तते इति कारणेन वर्णानाम् अनित्यत्वं स्वीकर्तव्यम्। अत्र वर्णध्वंसः भवति न्यायमते एव। केचन एवं वदन्ति, वर्णानां ध्वंसः वर्तते परन्तु वर्णध्वंसस्य प्रत्यक्षं न भवति अस्माकम् इति। कुतः इति ते वदन्ति। तान् प्रति प्रत्यक्षत्वम्, इन्द्रियग्राह्यत्वं शब्दध्वंसस्य समर्थ्यते। विवाद अध्यासितः शब्दध्वंसः इन्द्रियग्राह्यः ऐन्द्रियकप्रतियोगिक अभावत्वात् घटाभाववत् इति। अस्य अनुमानस्य अयमाशयः, कः भावः प्रत्यक्षः भवति इत्युक्ते, यस्य प्रतियोगी प्रत्यक्षः सः भावः प्रत्यक्षः भवति इति। प्रकृते घटाभावः ऐन्द्रियकप्रतियोगिकः वर्तते। तस्मात् सः यथा गृह्यते एवं शब्दध्वंसोऽपि ऐन्द्रियकप्रतियोगिकः इति कारणेन शब्दध्वंसोऽपि गृह्यते इति। तत्र प्रतिवादिनां शब्दध्वंसस्य अप्रत्यक्षत्वं वदतां तेषाम् आक्षेपः एवं वर्तते, घटाभावः दृष्टान्तः इत्युक्तं, परन्तु घटाभावे इन्द्रियसन्निकृष्टत्वं वर्तते। तस्मात् घटाभावः प्रत्यक्षः भवतु, शब्दध्वंसस्तु इन्द्रियसन्निकृष्टः नास्ति। तस्मात् शब्दध्वंसः नैव प्रत्यक्षः भवति, इन्द्रियग्राह्यः भवति इति तत्रैव उपाधिः उच्यते वा प्रतिपक्षः उच्यते वा इति प्रश्नः अग्रे। एवं घटाभावः ऐन्द्रियक आधारकः वर्तते। तस्य आधारः भवति भूतलं, तच्च ऐन्द्रियकमिति कारणेन ऐन्द्रियक आधारकत्वं घटाभावे वर्तते। शब्दध्वंसे तु ऐन्द्रियक आधारकत्वं नास्ति, तदाश्रयस्य आकाशस्य अतीन्द्रियत्वात्। तथा च ऐन्द्रियक आधारकत्वं नास्ति इति शब्दध्वंसः नैव प्रत्यक्षः इति तेषाम् अभिप्रायः। तत्र ग्रन्थकाराणां प्रश्नः, एवं वदता भवता किम् उपाधिः विवक्षितो वा अथवा प्रतिपक्षः उच्यते वा? उपाधिः इति पक्षे इन्द्रियसन्निकृष्टत्वम् उपाधिः, घटाभावे इन्द्रियसन्निकृष्टत्वं वर्तते, पक्षे तु नास्ति इति साध्यव्यापकत्वसाधनव्यापकत्वे निरूपणीये। एवम् ऐन्द्रियक आधारकत्वम् उपाधिः इति द्वितीयः उपाधिः, इदञ्च घटाभावे वर्तते, शब्दध्वंसे नास्ति इति साध्यव्यापकत्वं साधनव्यापकत्वं च वक्तव्यं भवति। एवं प्रतिपक्षः इति पक्षे उपाध्यभावात् पक्षे साध्याभावः साधनीयो भवति। शब्दध्वंसः इन्द्रियग्राह्यो न भवति, इन्द्रिय असन्निकृष्टत्वात् ऐन्द्रियकाधारकत्व अभावात् इति। अत्र उपाधिः इति वक्तुं न शक्यते। कुतः इत्युक्ते, तत्रापि प्रथमः उपाधिः भवति इन्द्रियसन्निकृष्टत्वम् इति। इदम् उपाधिः नैव भवति। कुतः इत्युक्ते, साध्यव्यापकेन भवितव्यम् उपाधिना, परन्तु अत्र साध्य अव्यापकत्वं भवति।
कथम् इत्युक्ते साध्यं वर्तते इन्द्रियग्राह्यत्वम् इन्द्रियग्राह्यत्वं नाम इन्द्रियग्रहणस्वरूपयोग्यत्वम् इत्यर्थः अत्र उपाधिः भवति इन्द्रियसन्निकृष्टत्वम् इन्द्रियसन्निकर्षश्च इन्द्रियग्रहणे सहकारी भवति तस्मात् इन्द्रियसन्निकृष्टत्वं नाम इन्द्रियग्रहणसहकारी योग्यतावत्वम् इत्यर्थः तथा च साध्यव्यापकत्वम् एवं वक्तव्यं यत्र यत्र स्वरूपयोग्यत्वं तत्र तत्र सहकारियोग्यत्वम् इति परन्तु यत्र यत्र स्वरूपयोग्यत्वं वर्तते तत्र सर्वत्र सहकारियोग्यत्वं वर्तते इति वक्तुं नैव शक्यते येन पदार्थेन सह इन्द्रियसन्निकर्षः न जातः कस्यापि इन्द्रियसन्निकर्षः न जातः तत्र स्वरूपयोग्यत्वं वर्तते परन्तु सहकारी समवधानरूपं सहकारियोग्यत्वं तत्र नास्ति इति साध्यव्यापकता भङ्गः जायते तस्मात् अयम् उपाधिः नैव भवितुमर्हति शब्दध्वंसस्य वर्तते इत्येव एतेषां समाधानं विशेषणता सन्निकर्षः वक्तव्यः विशेषणता सन्निकर्षेण शब्दध्वंसस्य प्रत्यक्षं भवति इति वक्तव्यं विशेषणता च साक्षात् सम्बन्धः भवति अभावः कुत्रापि परम्परासम्बन्धेनैव दृष्टः संयुक्तसमवायसम्बन्धे संयुक्तविशेषणतासम्बन्धेन गृहीतः अभावः कोऽपि इतोपि स्पष्टते तत्र अग्रे अग्रे शब्दध्वंसः साक्षात् गृह्यते इति वदति ग्रन्थकारः साक्षात् नाम स्वभावात्म स्वरूपसम्बन्धेन गृह्यते इति वदति अयं स्वरूपसम्बन्धः अन्यत्र तु इतरसम्बन्धः घटितः दृष्टः सन्निकर्षरूपेण दृष्टः तावदेव पृच्छति अग्रे वक्ष्यते द्वितीयः उपाधिः भवति ऐन्द्रियक आधारकत्वम् ऐन्द्रियक आधारकत्वं च घटाभावे वर्तते शब्दध्वंसे नास्ति इति अयम् उपाधिः भवति इति वक्तव्यं परन्तु उपाधिना साध्यसमव्याप्तेन भवितव्यं तदैव नाम उपाधिः कः भवति इत्युक्ते यः साध्यं प्रति स्वयं प्रयोजकी भवन् साध्यविषये हेतुम् अप्रयोजकं करोति सः उपाधिः भवति पुनः पुनः उच्यताम् उपाधिः कः भवति इत्युक्ते यः साध्यविषये स्वयं प्रयोजकी भवन् हेतुम् अप्रयोजकं करोति सः उपाधिः भवति प्रकृते एवं तदैव भवति यदा उपाधिः साध्यव्यापकः एवं साध्यव्याप्यश्च भवति यत्र उपाधिः भवति तत्र साध्यं भवति इत्युच्यते चेदेव तदा उपाधिः साध्यस्य प्रयोजकः इति वक्तुं शक्यते प्रकृते उपाधिः भवति ऐन्द्रियकाधारकत्वम् ऐन्द्रियकाधारकत्वम् इन्द्रियग्राह्यत्वरूपसाध्यस्य नैव प्रयोजकं भवति कुतः इत्युक्ते धर्माभावः आत्मनि वर्तते आत्मनि विद्यमाने धर्माभावे ऐन्द्रियक आधारकत्वरूपप्रयोजकं वर्तते मनोग्राह्यत्वात् तदाधारस्य आत्मनः तथा च ऐन्द्रियक आधारकत्वरूपप्रयोजकं वर्तते प्रयोज्यम् इन्द्रियग्राह्यत्वं मनसापि नैव गृह्यते धर्मध्वंसः इति कारणेन तत्र प्रयोज्यं नास्ति प्रयोजकं वर्तते नाम साध्यव्याप्तत्वं तस्य नैव भवति तस्मात् अयम् उपाधिः एव न भवति प्रतिपक्षः उच्यते इत्यस्मिन्नपि पक्षे प्रथमः प्रतिपक्षः भवति शब्दध्वंसः इन्द्रियग्राह्यः न भवितुमर्हति ऐन्द्रियकाधारकत्व अभावात् इन्द्रिय असन्निकृष्टत्वादिति द्वितीयः प्रतिपक्षः तत्र इन्द्रिय असन्निकृष्टत्वम् इति प्रतिपक्षः वर्तते इन्द्रिय असन्निकृष्टत्वं पक्षे नास्ति असिद्धम् इन्द्रियसन्निकर्षः एव वर्तते शब्दध्वंसस्य शब्दध्वंसः गृह्यते श्रोत्रेण तदेव इन्द्रियं तेन सह शब्दध्वंसस्य सन्निकर्षः वर्तते विशेषणतासम्बन्धः तस्मात् सन्निकृष्टत्वस्य सत्त्वात् असन्निकृष्टत्वहेतुः पक्षे नास्ति इति अयं प्रथमः प्रतिपक्षः असिद्धः तदुपरि तेषाम् आक्षेपः विशेषणतासम्पर्कः सन्निकर्षः साध्य समव्याप्तत्वम् उपाधेः अपेक्षितमिति कुत्र अस्मिन् ग्रन्थे अस्ति वा प्रयोजकः इति तु वर्तते उपाधिना प्रयोजकेन भवितव्यं साध्य समव्याप्तत्वं कुसुमाञ्जलिग्रन्थे नास्ति यावद् मया दृष्टं परन्तु सर्वे लिखन्ति उदयनाचार्याणां मते समनीयतत्त्वं पक्षेतरत्वस्य व्यावृत्त्यर्थमिति परन्तु तृतीयस्तबके वक्तारः इदानीं सन्ति एव ते जानीयुः तृतीयस्तबके व्यापकत्वमेव उक्तमस्ति साध्यव्यापकत्वेन अस्मिन् विषये तु साध्यसमव्याप्तत्वं स्वीकृत्य अयं वदति सत्यं अनेन उक्तं समीचीनं
ग्रन्थकारः कुत्रापि नोक्तवान् किल तथा लक्षणम् इति मम संशयं पृच्छामि अहं। मम निर्णयः नोच्यते वयं समव्याप्तत्वम् इष्टम् इति भवतः अभिप्रायः, परन्तु उपाधिलक्षणं कथयता ग्रन्थकारेण तथा नोक्तम् इति मया उच्यते। वदतु। इंद्रिय सन्निकृष्टत्वमेव वर्तते शब्दध्वंसस्य। शब्दध्वंसः नभोरूपे श्रोत्रे विशेषणता सन्निकर्षेण वर्तते इत्युक्तं। विशेषणता नाम विशिष्टज्ञाननिरूपिता प्रकारता इत्यर्थः। शब्दध्वंसस्य ईदृशविशेषणता नैव सम्भवति। कुतः इत्युक्ते प्रकारता तदैव भवति यदा तद्विशिष्टविशेष्यकं ज्ञानं स्यात्। तदाश्रयः भवति, शब्दध्वंसस्य आश्रयः भवति आकाशः, स च अतीन्द्रियः। तस्मात् कारणात् तद्विशेष्यकं विशिष्टज्ञानं नैव जायते। यदा विशिष्टज्ञानं नास्ति तन्निरूपितप्रकारतारूपा विशेषणतापि शब्दध्वंसस्य कथं सम्पद्यते? तस्मात् सन्निकृष्टत्वं नास्ति, असन्निकृष्टत्वं वर्तते इति प्रतिवादिनः आशयः। अत्र उत्तरं वर्तते, अत्र विशेषणता नाम विशिष्टज्ञाननिरूपितप्रकारता इति नार्थः। विशेषणता नाम स्वरूपसम्बन्धविशेषः सः, न तु विशिष्टज्ञाननिरूपितप्रकारता। यदि विशिष्टज्ञाननिरूपितप्रकारता एव विशेषणता इत्युच्यते तदा आत्माश्रयता स्यात्। अस्माभिः उच्यते घटाभावः भूतले विशेषणतया वर्तते इति कारणेन घटाभावस्य ग्रहणं जायते इति। घटाभावस्य ग्रहणं नाम ग्रहणकर्मत्वं, ग्रहणप्रकारत्वं घटाभावस्य भवति इति। विशेषणतायाः घटाभावे सद्भावात् ग्रहणकर्मत्वं सम्पद्यते इत्युच्यते। विशेषणता नाम यदा ग्रहणकर्मत्वमेव ग्रहणप्रकारता एव जायते तदा प्रकारतायाः सत्त्वात् प्रकारता सम्पद्यते इत्युक्तं स्यात्। एवं तर्हि आत्माश्रयता भवति इति कारणेन तत्र प्रकारतैव विशेषणता इति कथनमेव न सङ्गतं। कुतः इत्युक्तौ यदि तावत् प्रकारतैव विशेषणता अभिप्रेत तर्हि प्रकारता इत्येव उच्येत, विशेषणता इति किल उच्यते सर्वैरपि। न प्रकारता नहीं, प्रकारता विशेषणता पर्यायपदद्वयं नास्ति। प्रकारता तु ज्ञाने इच्छायां तत्रैव प्रकारते इति व्यवहारः। विशेषणं तु अज्ञायमानमपि विशेषणं भवितुमर्हति किल। विशेषणं तावत् विशेषणं व्यावर्तकम् इत्यर्थः। विशिनष्टिः विशेषणम् एवं किल, तत्र विद्यमानं तु भवितुमर्हति। समानार्थकता तो नास्ति। अस्ति चेत् एकं वदामि, तद्वति तत्प्रकारकत्वं प्रमायाः लक्षणं। सम्बन्धांशे भ्रमत्वं कथम् उच्यते इति प्रश्नः। तत्र किं भवति, संयुक्त सामान्यरूपम् अस्ति किल, अभिधेयत्वं मेयत्वस्य व्यभिचारी, अभिधेयत्वं मेयत्वस्य व्यभिचारी। सम्बन्धांशे भ्रमत्वं वक्तव्यं। सम्बन्धांशे भ्रमत्वं नाम कश्चन महान् सम्बन्धः, स्वरूपसम्बन्धावच्छिन्न मेयत्वत्वावच्छिन्न प्रतियोगिता सम्बन्धः। स्वरूपसम्बन्धावच्छिन्न प्रमेयत्वत्वावच्छिन्न प्रतियोगिता अप्रसिद्धः। तर्हि किं कुर्मः? तर्हि प्रतियोगितांशे प्रमेयत्वत्व स्वरूपसम्बन्धावच्छिन्न प्रतियोगितांशे प्रमेयत्वत्वावच्छिन्नत्वस्य भ्रमः इति वक्तव्यं। सम्बन्धांशे भ्रमः कथं प्रसिद्ध्यति इति चेत् तद् अन्तर्भावाय लक्षणं कर्तव्यम् इति लिखन्ति। किं लक्षणं तत्? तद्वति तत्प्रकारकत्वम् इति स्थाने तद्वद्विशेषिक तद्विशेषणक ज्ञानत्वं। तर्हि प्रकारता भिन्ना, विशेषणता प्रकारतापेक्षया विशेषणता भिन्ना इति लब्धं किल। कथं मया उक्तं किल, विशेषणं तावत् ज्ञाने विषयः भवेदिति निर्बन्धः नास्ति इति। संसर्गः अस्तु ज्ञाने विषयः भवति इति निर्बन्धः नास्ति। अभिलप्यमानः न भवति किल संसर्गः। भूतलं घटवति इति ज्ञाने संसर्गः अभिलप्यमानः अस्ति, संसर्गतया प्रतीयते इति वदामः, तत् न भवति इत्येव भाति। अथवा प्रतीयतां मया तद् प्रकारतया विषयः, प्रकारतया विषयो न भवति तस्य कोऽर्थः? प्रकार
तदेव अनेन महाभागेन तदेव उच्यते अनेन सम्बन्धान्तर सम्बन्धान्तरमन्तरेण विशिष्टप्रत्ययजननयोग्यत्वं स्वरूपसम्बन्धः सम्बन्धान्तरमन्तरेण विशिष्टप्रत्ययजननयोग्यत्वं तत् उभयस्वरूपं भवितुमर्हति भिन्नं न भवति भोः कथं सम्बन्धिभ्यां भिन्नं न भवति स्वरूपसम्बन्धस्तु सम्बन्धिभ्यां भिन्नो नास्ति भवान् अस्मानेव पश्यति चेत् भवतः समयः गच्छति भवतः समयं भवानेव गृह्णातु तस्मात् विशेषणता नाम विशिष्टज्ञाननिरूपितप्रकारता इति नैव स्वरूपसम्बन्धविशेषः आकाशम् अप्रत्यक्षमपि तद्विशेषकं विशिष्टज्ञानं न जायते चेदपि तत्र स्वरूपसम्बन्धविशेषरूपायाः विशेषणतायाः सत्त्वात् इन्द्रियसन्निकृष्टत्वमेव वर्तते असन्निकृष्टत्वरूपः प्रथमः प्रतिपक्षः असिद्धिमुद्भाव्य दूषितः इतोपि तत्र कश्चन प्रश्नः वर्तते विशेषणता सन्निकर्षः वर्तते शब्दध्वंसेन सह श्रोत्रस्य एतेन सन्निकर्षेण गृह्यते शब्दध्वंसः इत्युच्यते परन्तु सर्वोऽपि अभावः परम्परासम्बन्धेन संयुक्तविशेषणतया समवेतविशेषणतया समवेतसंवेतविशेषणतया वा इत्येवं परम्परासम्बन्धेन अभावः गृह्यमाणः दृष्टः विशेषणता च साक्षात् सम्बन्धो भवति साक्षात् सम्बन्धेन अभावस्य ग्रहणम् अन्यत्र अदृष्टम् अत्र कल्प्यते भवता इति अत्र प्रश्नः अन्यत्र अदृष्टमपि अत्र कल्पनीयमेव नाम अभावः परम्परासम्बन्धेन गृह्यमाणः दृष्टः कुत्र इत्युक्ते यः अभावः इन्द्रियसम्बद्धेषु पदार्थेषु वर्तते इन्द्रियसम्बद्धं भवति भूतलं तत्र वर्तते घटाभावः इन्द्रियेव वर्तते तत्र सः अभावः साक्षात् सम्बन्धेनैव गृह्यते इति वक्तुं शक्यते यदि अन्यत्र अभावस्य ग्रहणं परम्परासम्बन्धेन एव दृष्टं साक्षात् सम्बन्धेन न दृष्टमिति कारणेन अत्रापि तथा नैव भवति साक्षात् सम्बन्धेन नैव गृह्यते इत्युच्यते तर्हि रूपं रसः गुणः स्पर्शः इत्येवम् एते सर्वेपि गुणाः संयुक्तसमवायसन्निकर्षेण परम्परासम्बन्धेन गृह्यमाणाः दृष्टाः एवं रूपादिकमिव शब्दोऽपि गुणः तस्मात् ते यथा परम्परासम्बन्धेन गृह्यन्ते तथैव अत्र शब्दोऽपि परम्परासम्बन्धेन गृह्यतां साक्षात् सम्बन्धः समवायरूपः श्रोत्रेण सह शब्दस्य यः प्रतिपादितः सः न स्यात् यथा अन्यत्र अदृष्टमपि गुणस्य साक्षात् सम्बन्धेन ग्रहणं शब्दविषये कल्प्यते एवम् अन्यत्र अदृष्टमपि अभावविषये साक्षात् सम्बन्धेन ग्रहणं शब्दध्वंसेऽपि कल्पनीयम् इत्युक्त्वा इन्द्रियसन्निकृष्टत्वं वर्तते शब्दध्वंसस्य असन्निकृष्टत्वरूपः प्रथमः प्रतिपक्षः असिद्धः एवं द्वितीयः प्रतिपक्षः वर्तते शब्दध्वंसः इन्द्रियग्राह्यो न भवितुमर्हति अतीन्द्रिय आधारकत्वात् इति अत्र अतीन्द्रिय आधारकत्वं वस्तुतः व्यभिचारी भवति द्रव्यत्वम् अतीन्द्रिय आधारकं तस्य आश्रयः ऐन्द्रियकः घटः यथा एवं द्रव्यं गगनमपि तथा च विशेषणता सम्बन्धः स्वरूपसम्बन्धविशेषः एव विशेषता विषय विशेषता अत्र नैव प्रस्तुतः अत्र ग्रन्थे नैव निरूपितः अन्यः विषयः विशेषणतैव सम्बन्धः वदतु समीचीनम् अतीन्द्रिय आधारकत्वं हेतुः अतीन्द्रिय मात्र आधारकत्वम् इत्युक्तं तत्र परिहारार्थम् ऐन्द्रियकाधारकत्व अभावः इति उच्यते ऐन्द्रियकाधारकत्व अभावः द्रव्यत्वे नास्ति ऐन्द्रियकाधारकत्वं वर्तते अतीन्द्रियाधारकत्वेन सह तस्मात् ऐन्द्रियकाधारकत्वाभावरूपहेतुः तत्र नास्ति इति नैव व्यभिचारः एवमपि आकाशगुणे शब्दे वायुगुणे स्पर्शे च तस्यैव मात्रशब्दस्यैव ऐन्द्रियकाधारकत्वाभावः इत्यर्थः ऐन्द्रियक आधारकत्वाभाव विशिष्ट अतीन्द्रिय आधारकत्वम् इति चेत् अतीन्द्रिय मात्र आधारकत्वं तर्हि दोषः तथा उच्यते चेत् एवमपि ऐन्द्रियकाधारकत्वाभावः एव हेतुः तेन सह अतीन्द्रियाधारकत्वं विभुपदार्थे अस्ति विभुपदार्थे अस्ति अभावः ऐन्द्रियक आधारकत्वाभाव अनाधार पदार्थे अस्ति अतः साधारत्वम् इति उच्यते ऐन्द्रियकाधारकत्वाभावः
हेतुः स च आकाशगुणे शब्दे वायुगुणे स्पर्शे च वर्तते वायुः एवम् आकाशञ्च अतीन्द्रियमेव ऐन्द्रियकं न भवति इति ऐन्द्रियकाधारकत्वाभावः अस्ति इन्द्रियग्राह्यत्वमेव अस्ति अग्राह्यत्वं साध्यं नास्ति इति व्यभिचारः स्यात् अतः अभावत्वे सति इत्युक्तम् अभावत्वञ्च विशेषणञ्च तत्र शब्दे एवं स्पर्शे च नास्ति इति विशेषणाभावप्रयुक्तः विशिष्टाभावः तथा च हेतुर्नास्ति इति अत्र व्यभिचारः नास्ति अयं द्वितीयः प्रतिपक्षः तैः समर्च्यते अयमपि दुष्टः एव यतः अयं हेतुः सोपाधिकः वर्तते कः उपाधिः इत्युक्ते योग्यता विरहः उपाधिः अत्र दृष्टान्तः भवति परमाणौ विद्यमानः गुरुत्वाभावः अत्र गुरुत्वाभावः अभावत्वे सति इति हेतौ वर्तते इति कारणेन गुरुत्वाभावः स्वीकृतः परमाणु विद्यमानः गुरुत्वाभावः योग्यता विरहवान् तत्र योग्यता नास्ति उपाधिः वर्तते दृष्टान्ते एवं पक्षे नास्ति शब्दध्वंसे योग्यता वर्तते तस्मात् योग्यता विरहरूप उपाधिः तत्र नास्ति इति साध्यव्यापकत्वं साधन अव्यापकत्वं च भवति तदुपरि तेषाम् आक्षेपः तत् पार्थिवपरमाणु गुरुत्वं तु अस्ति किल वायुपरमाणु गुरुणी द्वे रसवती गुरुणी द्वे तेजसी तेजः परमाणु वायुपरमाणु विद्यमानः गुरुत्वाभावः नमस्कारं नमस्कारं तत्र योग्यता विरहः तथा निर्बन्धः नास्ति नहीं तथा निरूप्यतां परन्तु सर्वत्र पृथिव्यां पतनप्रतिबन्धकत्वेन गुरुत्वम् अनुमीयतां तावता तत्र इदानीं पश्यतु रूपं घटे अस्ति परमाणुः किमर्थं रूपम् अङ्गीकर्तव्यं घटस्य प्रत्यक्षत्वार्थं घटे रूपम् अङ्गीकर्तव्यम् इति मन्यतां घटस्य प्रत्यक्षत्वार्थं तु उद्भूतरूपम् अङ्गीकर्तव्यं परमाणुः किमर्थम् अङ्गीकर्तव्यं द्वणुके किमर्थम् अङ्गीकर्तव्यम् योग्यता विरहः उपाधिः भवति सः पक्षे नास्ति शब्दध्वंसे योग्यता वर्तते योग्यता विरहरूपः उपाधिः पक्षे नास्ति इति इदम् अस्ति किल आसन्न अविरुद्धयोः असंसर्गस्तु इत्यादिकम् अत्र एव अस्ति कालविप्रकर्षेण देशविप्रकर्षः कालविप्रकर्षः उपाधिः भवति इति तदुपरि तेषाम् आक्षेपः अत्र हेतु उपाध्योः ऐक्यं वर्तते हेतुः भवति ऐन्द्रियकाधारकत्वाभावः उपाधिः भवति योग्यताविरहः योग्यत्वं नाम ऐन्द्रियकाधारकत्वमेव तथा च ऐन्द्रियकाधारकत्व अभावः एव हेतुः ऐन्द्रियकाधारकत्व अभावरूप योग्यताविरहः एव अत्र उपाधिः भवति इति यदा हेतु उपाध्योः ऐक्यं भवति तदा हेतुमतिपक्षे उपाधिः अपि अस्ति इति साधनव्यापकत्वमेव स्यात् साधन अव्यापकत्वं तु तस्य नैव घटते एवं विधेन व्यभिचार उद्भावनं वा प्रतिपक्ष उन्नयनं वा नैव सम्भवति इति अयम् उपाधिः नैव भवति इति तत्र समाधानम् एवं सति हेतु उपाध्योः ऐक्ये कथिते सति योग्यता नाम ऐन्द्रियक आधारकत्वम् इत्युक्तं स्यात् परन्तु ऐन्द्रियक आधारकत्वं नैव योग्यता इति वक्तुं शक्यते यतः धर्मध्वंसे ऐन्द्रियकाधारकत्वं वर्तते आत्मनः ऐन्द्रियकत्वात् ऐन्द्रियकाधारकत्वं वर्तते परन्तु इन्द्रियग्राह्यत्वं नास्ति तस्मात् अत्र ऐन्द्रियकाधारकत्वमेव इन्द्रियग्रहणयोग्यता इति वक्तुं न शक्यते तत्र ऐन्द्रियकप्रतियोगिकत्वमेव योग्यता इति वक्तव्यं तद्विरहः दृष्टान्ते वर्तते शब्दध्वंसे तु ऐन्द्रियकप्रतियोगिकत्वं वर्तते ऐन्द्रियकप्रतियोगिकत्वरूपयोग्यता विरहः नास्ति इति साध्यव्यापकत्वं साधनव्यापकत्वं च भवति इति अयम् उपाधिः भवति तथा च सोपाधिकत्वात् अयं द्वितीयः अपि प्रतिपक्षः नैव समीचीनः एवञ्च प्रकृतानुमानम् असत्प्रतिपक्षं निरुपाधिकञ्च तस्मात् एतेन अनुमानेन इन्द्रियग्राह्यत्वं तस्य सिद्ध्यति इति शब्दध्वंसस्य प्रत्यक्षम् अवश्यम् अङ्गीकरणीयम् इति प्रत्यक्षविषये बहुधा समय 10 निमेषपर्यन्तमस्ति शब्दध्वंसस्य प्रत्यक्षं भवति इति निरूप्य एतस्य विषये अनुमानमपि प्रमाणं भवति इति निरूप्यते शब्दः अनित्यः कार्यत्वात् भावत्वे सति इति योजनीयम् अन्यथा ध्वंसे व्यभिचारः स्यात् तथा च भावत्वे सति कार्यत्वात् घटवत् अत्र तं विना
सा सामग्री कश्चन नियमः उक्तः किल यत्र कुत्रचित् देशे काले वा निरूप्यते अस्ति भो अत्र अन्तिमनिर्णयः अत्रैव अस्ति किल शब्दध्वंसस्य प्रत्यक्षत्वविषये किल तत्र अयमेव विषयः वक्तव्यः प्रतियोगिनं विहाय यस्य यावती ग्रहणसामग्री तं विहाय सः अभावः यत्र कुत्रचित् निरूप्यते देशे काले वा भावप्रत्यक्ष अधिकरणप्रत्यक्षं कारणमिति नियमः नास्ति तथा नास्ति तत्र किं तथैव तत्र किं वदति शब्दध्वंसः उभयत्र निरूप्यते शब्दध्वंसस्तु आकाशे ज्ञायते भूतले ज्ञायते निवृत्तः कोलाहलः इत्यत्र भूतले ज्ञायते आकाशे कथं ज्ञायते इति एतावत्पर्यन्तं प्रश्नः आकाशस्य अतीन्द्रियत्वात् आकाशे कथं ज्ञायते इति समाधानं वदति दैशिकविशेषणता एकः स्वरूपसम्बन्धः अपरः स्वरूपसम्बन्धेन शब्दध्वंसः आकाशे न ज्ञायतां निवृत्तः कोलाहलः इदानीं श्रुतपूर्वः गकारो नास्ति इत्यादौ अयम् अभावः अन्यस्मिन् देशे वा काले वा निरूप्यते दैशिकविषयणता सम्बन्धेन इत्युक्तमस्ति तर्हि प्रश्नः कृतः उपरि रूपादपि तथैव स्वीक्रियतां स्वरूपसम्बन्धेनैव रूपं गृह्यते सर्वं तत्र अस्ति रूपं गृह्यते रसः गृह्यते स्वरूपसम्बन्धेन इति तत्र अनुभवसिद्धः समवायसम्बन्धः अस्ति यतः इदानीं वेदान्तिनः नाङ्गीकुर्वन्ति किल अत एव इदं वक्तव्यम् अत्र अनुभवसिद्धः स्वरूपसम्बन्ध वीणायां शब्दः इति न अनुभवसिद्धः समवायसम्बन्धः तत्र अस्ति अतः समवायस्य स्वरूपसम्बन्धः स्वीकृतः अनवस्थाभयात् अत्र तु अनुभवसिद्धः कोऽपि किमपि सम्बन्धान्तरं नास्ति इति कृत्वा स्वरूपसम्बन्धः एव इदं सर्वम् अत्रैव अस्ति अस्तु निवृत्तः अस्ति सरि भवनावच्छिन्न आकाशे एव सा निवृत्तिः वर्तते निवृत्तिः वर्तते भवनावच्छिन्न आकाशे एव परन्तु पङ्क्तिकाशे निरूप्यते इति प्रत्यक्षः अस्मिन् भूतले घटो नास्ति शब्दो नास्ति इति प्रत्यक्षं वदति सः तद्वृत्तित्वेन दैशिकविषयणता सम्बन्धस्तावत् वदामि दैशिकविषयणता सम्बन्धः अन्यः स्वरूपसम्बन्धः अन्यः स्वरूपसम्बन्धेन प्रतियोगिसमवायदेशे सः वर्तते दैशिकविषयणता सम्बन्धेन भिन्नदेशेपि सः वर्तते इति उच्यते एवं भवनावच्छिन्न आकाशः इत्यत्र आकाशस्तु सत्यं भो भवनावच्छिन्न आकाशः इत्यत्र आकाशः अतीन्द्रियः अत एव भवनदेशे एव सः विषयः सत्यं तत् यत्र कुत्रचित् निरूप्यते देशे काले वा इति अस्ति किल इदानीम् आकाशं सर्वेपि साक्षात् कुर्वन्ति वा न साक्षात् कुर्वन्ति परन्तु मास्तु सा गतिः तैः नोक्ता ग्रन्थः अधिकरणग्राहक तत्र मुक्तावल्याम् एका पङ्क्तिरस्ति अन्यथा शब्द गन्ध रूपाणां तद् शब्दरस तद् अधिकरण अप्रत्यक्षत्वे अधिकरणस्वरूपत्व खण्डन प्रकरणे तत्तत् शब्दगन्धरसाद्यभावानां तत् अप्रत्यक्षत्वापत्तेः इत्यस्ति किल तदपि इदं योजनीयम्
अन्यथा तत् परन्तु ग्रन्थ तदानीं वदामि तत्र विषयं वदामि। वायौ रूपाभावः अस्ति। वायौ रूपाभावः इति भवद्रीत्या भवितुमर्हति। वायुः रूपाभाववान् इति तु प्रत्यक्षं नास्ति। वायुः रूपाभाववान् इति प्रत्यक्षं तु नास्ति। तद्वत् आकाशस्य तावत् उपनीतत्वेन भानं तु इष्यते एव। ग्रन्थकारस्य इदं नोक्तवान्। अत्र तु अभाव विषयकं निर्विकल्पकं नास्ति। तद् उपनीतभानं भवति चेत् अभावांशेन शुद्ध अभावांशेन एतैः किम् उच्यते शब्दध्वंस विशेषणतया आकाशः भासताम् उपनीतः विशेषतया सामान्यतः अस्ति। मधुरानाथैः कुत्रचित् उक्तं तत् उपनीतं उपनीतं विशेषतया अस्तु तद् परन्तु ग्रन्थे तु एवम् उक्तमस्ति। दैशिकविषयणता सम्बन्धेन तत्र भवने शब्दध्वंसः प्रत्यक्षः। भवनं नाम किं भूतलं वा किमपि निरूपणम्। आकाशे तु न भवति इति ग्रन्थकारेण उक्तमस्ति। प्रतियोगिसमवायदेशवृत्तिरेव भवान् समापयतु। ध्वनेः विषये शब्दः एतेषां प्रश्नस्य समाधानम् उक्त्वा समापयतु। ध्वनिपक्षं स्वीकृत्य ध्वनिस्तु वायवीयः किल वायवीयः तत्र कथम् अनित्यत्व अनुमानं किल भवता उच्यते। शब्दः अनित्यः कार्यत्वादिति अनुमानं वर्तते। ध्वनौ तावत् किं भवति सिद्धसाधनं भवति। अत्र ध्वनिविषये एवं निरूपितं वर्तते। शब्दः अनित्यः कार्यत्वात् घटवते इत्यनुमानम्। अत्र सोऽयं गकारः इति प्रत्यभिज्ञा बाधिका वर्तते। नित्यत्वं निरूपयन्ती प्रत्यभिज्ञा बाधिका वर्तते। तस्याः बाधः अनुमानस्य भवति इति आक्षेपः। तत्र सा प्रत्यभिज्ञा भ्रान्तिः कुतः इत्युक्ते श्रुतश्रूयमाणौ गकारौ भिन्नौ विरुद्धधर्माधिकरणत्वादिति एतेन हेतुना तीव्रत्व मन्दरत्वरूपविरुद्धधर्माधिकरणत्वादित्येतेन हेतुना तत्र भेदः ज्ञातुं शक्यते। भेददर्शनरूपबाधस्य सद्भावात् सा प्रत्यभिज्ञा भ्रान्तिः। यदा सा भ्रान्तिः तस्याः बाधः अनुमानस्य वक्तुं न शक्यते इति। तत्र अनुमानावसरे विरुद्धधर्माधिकरणत्वं वर्णानाम् उच्यते। परन्तु विरुद्धाः धर्माः तीव्रत्वमन्दरत्वादयः ते च ध्वनिधर्माः न तु वर्णस्य। तस्मात् विरुद्धधर्म अधिकरणत्वं ध्वनावेव वर्णस्य नास्ति। तस्मात् तेन हेतुना भेदः कथं सम्पादयितुं शक्यते इति। सन्तु ध्वनयोपि अत्र ग्रन्थे मया उक्तम् तदेव मया परन्तु वेदान्तग्रन्थेषु अद्वैतिनां ग्रन्थेषु अस्माकं ग्रन्थेषु अपि उदयनाचार्यैः समव्याप्तत्वं स्वीक्रियते इति अनुदितमस्ति। एवं वा? एवम् अनुदितमस्ति। मया अत्र ग्रन्थे दृष्टं नास्ति। अस्तु समीचीनं सम्यक् उक्तं शशधरमिश्रः। वर्णानाम् अनित्यत्वे वर्णसमूहरूपस्य पदस्यापि अनित्यत्वं पदसमूहरूपस्य वाक्यस्यापि अनित्यत्वं
तथा च वाक्यात्मकः वेदः अपि अनित्यः इति सिद्धम्।